नमस्कारः। अस्माकं न्यायवर्गे भवतां सर्वेषां स्वागतम्। आदौ मङ्गलश्लोकः। निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। पूर्वस्मिन् वर्गे मङ्गलश्लोकः दृष्टः, अनन्तरं मङ्गलवादः इत्यपि दृष्टः, कार्यकारणभावः अपि तत्र दृष्टः अस्ति अस्माभिः। मङ्गलं वेदबोधितकर्तव्यताकम् अलौकिक अविगीतशिष्टाचारविषयत्वात् दर्शादिवत् इति तत्र अनुमानवाक्यम् अपि तत्र कार्यकारणभावः इति अस्माभिः दृष्टः अस्ति। इदानीं ततः अग्रे वयं गच्छामः। तर्कसङ्ग्रहः इति श्लोके मङ्गलश्लोके निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। तर्हि अत्र तर्कसङ्ग्रहः इत्यस्य अर्थः कः इति इदानीम् उच्यते। तर्कसङ्ग्रहः तर्क्यन्ते प्रतिपाद्यन्ते इति तर्काः द्रव्यादि सप्तपदार्थाः तेषां सङ्ग्रहः संक्षेपेण स्वरूपकथनं क्रियते इत्यर्थः। कस्मै प्रयोजनाय इत्यतः आह सुखबोधाय इति। सुखेन अनायासेन बोधः on the top there's a 4 lines extreme left. Okay, there you go. Okay. सुखेन अनायासेन बोधः, maybe a little bit more big. Okay. I'm able to see. Okay. सुखेन अनायासेन बोधः पदार्थज्ञानं तस्मै इत्यर्थः। ननु बहुषु तर्कग्रन्थेषु सत्सु किमर्थम् अपूर्वग्रन्थः क्रियते इत्यतः आह बालानाम् इति। तेषाम् अतिविस्तृतत्वात् बालानां बोधः न जायते इत्यर्थः। ग्रहणधारणपटुः बालः न तु स्तनन्दयः किं कृत्वा क्रियते इत्यतः आह निधाय इति। विश्वेशं जगन्नियन्तारं शिवं हृदि निधाय नितरां स्थापयित्वा सर्वदा तद् ध्यानपरः भूत्वा इत्यर्थः। गुरूणां विद्यागुरूणां वन्दनं नमस्कारं विधाय कृत्वा इत्यर्थः। तर्हि इदानीं ततः अग्रे तर्कसङ्ग्रहः इत्यस्य अर्थः कः इति इदानीम् उच्यमानम् अस्ति। तर्क्यन्ते, तर्कः इत्युक्ते सामान्यतया लाजिक् इत्यस्मिन् अर्थे वयं शब्दस्य प्रयोगं कुर्मः, परन्तु अत्र लाजिक् इति अर्थः नास्ति। अत्र तर्क्यन्ते प्रतिपाद्यन्ते, तर्क्यन्ते इत्युक्ते प्रतिपाद्यन्ते तर्काः। अत्र किं प्रतिपाद्यन्ते अथवा अत्र किम् अस्ति, विषयः कः इति चेत् द्रव्यादि सप्तपदार्थाः प्रतिपाद्यन्ते, तदेव तर्कः। तर्कः इत्युक्ते प्रतिपाद्यन्ते द्रव्यादि सप्तपदार्थाः प्रतिपाद्यन्ते, तेषां सङ्ग्रहः। सङ्ग्रहः नाम संक्षेपेण स्वरूपकथनं, संक्षेपेण स्वरूपकथनं सङ्ग्रहः। कस्मै प्रयोजनाय, किमर्थं तर्कसङ्ग्रहः क्रियते, किमर्थं करणीयम् इति चेत् किं प्रयोजनं, कस्मै प्रयोजनम् इत्यतः आह सुखबोधाय इति। सुखबोधः इत्युक्ते सुखेन अनायासेन, सुखबोधः इत्युक्ते अनायासेन बोधः, सुलभतया बोधः भवतु। किं, कस्य बोधः इति चेत् पदार्थज्ञानं, पदार्थानां ज्ञानं, पदार्थानां ज्ञानानां बोधः सुलभतया भवतु। तस्मै इत्युक्ते बालानां बोधः भवतु। तर्हि इदानीं पूर्वपक्षी पृच्छति, ननु बहुषु ग्रन्थेषु तर्कग्रन्थेषु सत्सु किमर्थम् अपूर्वग्रन्थः क्रियते इत्यतः आह बालानाम् इति। अस्तु, तत्र बहवः ग्रन्थाः सन्ति, तर्कग्रन्थाः। इतः पूर्वमपि अन्नभट्टेन तर्कसङ्ग्रहः इति ग्रन्थः रचितः, तस्मात् पूर्वमपि बहवः ग्रन्थाः सन्ति खलु। तर्हि किमर्थम् अयं नूतनः ग्रन्थः क्रियते, अपूर्वः ग्रन्थः क्रियते इत्यतः आह बालानां सुखबोधाय।
तर्हि बालानाम् इत्युक्ते तत्र तेषाम् अतिविस्तृतत्वात् बालानां बोधः न भवति इत्यर्थः। इत्युक्ते इतः पूर्वमपि बहवः ग्रन्थाः आसन्, तैः अपि तेभ्यः अपि ज्ञानं भवति खलु, बालानां बोधः भवति खलु, तर्हि किमर्थम् अयं ग्रन्थः रचितः इति चेत् पूर्वं ये ग्रन्थाः आसन् ते ग्रन्थाः अतिविस्तृताः, तत्र बहु अधिकं विवरणं दातम् अस्ति। तादृशविवरणस्य ग्रहणसामर्थ्यं बालेषु न भवति इति कृत्वा अयं ग्रन्थः रचितः। तर्हि इदानीं बालानां सुखबोधाय इति उक्तं, तर्हि बालः नाम कः इत्युक्ते सुखम् इत्युक्ते अनायासेन इति उक्तं। बालः नाम ग्रहणधारणपटुः बालः। तर्हि ग्रहणधारणपटुः बालः, तर्हि यस्मिन् ग्रहणसामर्थ्यं भवेत्, धारणसामर्थ्यमपि भवेत्, ग्रहणधारणसामर्थ्यं पटुः अपि भवेत्, तादृशः बालः। अनन्तरम् अग्रे अपि उच्यते अधीतव्याकरणकाव्यकोश अनधीतन्यायशास्त्रः बालः। बालः कः इति चेत् यः व्याकरणं येन अधीतं, काव्यं कोशादिकं येन अधीतं, परन्तु न्यायशास्त्रं एतावता न अधीतं, सः एव बालः। बालः इत्युक्ते सामान्यतया वयं किं वदामः, शिशुः यः दुग्धं पिबति शिशुः इति वयं वदामः, परन्तु अत्र तादृश अर्थः नास्ति। बालः इत्युक्ते यस्मिन् धारणपटुत्वं वर्तते, अपि च यः व्याकरणं काव्यं कोशादिकं येन अधीतं, परन्तु एतावता अनधीतं न्यायशास्त्रम् एतावता न अधीतं, तादृशः एव बालः। तस्य कृते एव अयं ग्रन्थः रचितः। ओके, निधाय इति विश्वेशं जगन्नियन्तारं शिवं हृदि निधाय नितरां स्थापयित्वा सर्वदा तद् ध्यानपरः भूत्वा इत्यर्थः। गुरूणां विद्यागुरूणां वन्दनं नमस्कारं विधाय कृत्वा इत्यर्थः। तत्र मङ्गलश्लोके निधाय इति उक्तं, निधाय हृदि विश्वेशं, तर्हि जगन्नियन्तारं शिवं मनसि निधाय, मनसि सम्यक्तया स्थापयित्वा, नितरां स्थापयित्वा, सर्वदा ध्यात्वा, ध्यानं कृत्वा, तदनन्तरं गुरुवन्दनं विद्यायाः दानं यः करोति विद्यागुरु, तादृशगुरूणां वन्दनं कृत्वा नमस्कारं कृत्वा इत्यर्थः। तदेव तत्र मङ्गलश्लोके मङ्गलश्लोके इदानीं सम्पूर्णतया मङ्गलश्लोकस्य अर्थः कः इति एतावता उक्तं। तर्हि दीपिकायां किं किम् अस्ति इति दृष्टं। न्यायबोधिन्यां गतवर्गे दृष्टमासीत्, मङ्गलश्लोकः दृष्टः अस्ति। अखिलागमसञ्चारी श्रीकृष्णाख्यं परं महः, अखिलागमसञ्चारी श्रीकृष्णाख्यं परं महः ध्यात्वा गोवर्धनसुधीः तनुते न्यायबोधिनीम्। ओके, तत् मङ्गलश्लोक अस्माभिः पूर्वं दृष्टं, मङ्गलश्लोकः दृष्टः। इदानीं चिकीर्षितस्य ग्रन्थस्य निर्विघ्नपरिसमाप्त्यर्थम् इष्टदेवतानमस्कारात्मकं मङ्गलं शिष्यशिक्षार्थं ग्रन्थादौ निबध्नाति निधाय इति. This also we saw to complete the grantha that तदपि दृष्टमस्ति। इदानीं अत्र तर्कसङ्ग्रहविषये अत्र यदुक्तमस्ति दीपिकायां तत्र किञ्चित् इतोपि विवरणं दातव्यमस्ति। बालः कः इति मया उक्तम्। अधीतव्याकरणकाव्यकोशत्वे सति अनधीतन्यायशास्त्रत्वं बालस्य लक्षणं। बालस्य लक्षणं किम् इति चेत् अधीतव्याकरणकाव्यकोशत्वे सति अनधीतन्यायशास्त्रत्वम् एव बालस्य लक्षणम्। ओके, तर्कसङ्ग्रहः। तर्क्यन्ते प्रमितिविषयी क्रियन्ते यथार्थज्ञानविषयी क्रियन्ते इति तर्काः। इत्युक्ते तत्र द्रव्यादिसप्तपदार्थाः एव तर्काः।
यथार्थज्ञानविषयीकरन्ते एते द्रव्यादयः अस्माकं ज्ञानस्य विषयाः सन्ति ज्ञानं यद् अविषयम् आसीत् इदानीं विषयीक्रियन्ते तर्कः इत्यनेन विषयीक्रियन्ते जगति ये पदार्थाः सन्ति तेषां सर्वेषां विषयीकरणम् एव तर्कः एतादृश यथार्थज्ञानविषयत्वं तेषां द्रव्यादिसप्तपदार्थानां सङ्ग्रहः तर्कसङ्ग्रहः तर्हि अस्मिन् ग्रन्थे तर्कसङ्ग्रहग्रन्थे किं किम् उच्यते इति चेत् संक्षेपेण उद्देशः लक्षणं परीक्षा इति त्रयमपि अस्मिन् ग्रन्थे उच्यते उद्देशः लक्षणं परीक्षा तर्हि तर्कसङ्ग्रहः इति वस्तुतः अन्वर्थसंज्ञा अर्थमनुसृत्य संज्ञा कृता इत्युक्ते एवमेव नामकरणम् इति नास्ति अत्र तर्क्यन्ते प्रतिपाद्यन्ते द्रव्यादिपदार्थाः सप्तपदार्थाः तेषां सङ्ग्रहः इति अन्वर्थः अर्थमनुसृत्य संज्ञा कृता तर्हि इदानीम् अस्मिन् ग्रन्थे उद्देशः लक्षणं परीक्षा इति वर्तते तर्हि उद्देशः नाम कः नाममात्रेण सङ्कीर्तनं वस्तूनां विभागप्रदर्शनम् उद्देशः इत्युक्ते अस्मिन् ग्रन्थे के विषयाः सन्ति तेषां केवलं नाममात्रेण उल्लेखः इदानीं द्रव्यगुणकर्मसामान्यविशेषसमवाय अभावाः सप्तपदार्थाः इति यद् अहं वदामि तत्तु उद्देशः अस्ति केवलं विवरणं न दत्तं द्रव्यं नाम किं गुणः नाम कः किमपि न उक्तं द्रव्यगुणकर्मसामान्यविशेषसमवाय अभावाः सप्तपदार्थाः इति उद्देशः केवलं नामग्रहणमात्रेण वस्तूनां विभागप्रदर्शनं केवलं विभागप्रदर्शनं नाममात्रेण इति उद्देशः show that slide na that you're reading from which book Uttah Patati no I'm not reading from anything I'm just telling you I'm not reading from any book I'm just telling you सप्तपदार्थाः सन्ति तत् उद्देशः इत्युक्ते नामग्रहणमात्रेण वस्तुना विभागः येन यत्र उच्यते तदेव उद्देशः अस्ति ओके अस्मिन् यदि अहं द्रव्यगुणकर्मसामान्यविषयसमवायः इति वदामि अस्मिन् वाक्ये लक्षणानि न प्रदर्शितानि किन्तु तेषां नामग्रहणम् एव इति कृत्वा तत्र संख्या एव प्रदर्शिता ओ सप्तपदार्थाः सन्ति इति एवं बहुत्र दृश्यते गुणाः 24 गुणाः उद्देश्यः अस्ति वा तत्र उद्देश्यः उद्देश्यं वा इति वदति उद्देश्यः तत्र अस्तु तर्हि इदानीं द्वितीयः भागः अथवा प्रथमभागः अस्ति उद्देशः द्वितीयभागः अस्ति लक्षणं तृतीयभागः अस्ति परीक्षा तर्कसङ्ग्रहग्रन्थे त्रयः भागाः सन्ति उद्देशलक्षणं परीक्षा द्वितीयभागः अस्ति लक्षणं तर्हि लक्षणं नाम किम् असाधारणधर्मः लक्षणम् असाधारणधर्मः लक्षणम् इत्युक्ते यस्मिन् लक्षणे यत्र लक्षणे अतिव्याप्ति अव्याप्ति असम्भवदोषाः न भवन्ति एकः अपि दोषः नास्ति किन्तु असाधारणधर्मः अस्ति तदेव लक्षणम् इति उच्यते तर्हि लक्षणस्य लक्षणं किम् इति चेत् अव्याप्ति अतिव्याप्ति असम्भवदोषरहित एव असाधारणधर्मः लक्षणम् इत्युक्ते यत्र दोषाः न सन्ति अव्याप्ति अतिव्याप्ति असम्भवदोषाः न सन्ति अपि च यः असाधारणधर्मः तदेव लक्षणं यस्य लक्षणं वयं कुर्मः तदस्ति लक्ष्यम् इदानीं गोः लक्षणं क्रियते चेत् गौः लक्ष्या भवति तर्हि लक्ष्यस्यैव लक्षणं वयं कुर्मः तर्हि यस्मिन् लक्ष्ये अव्याप्ति अतिव्याप्ति असम्भवदोषत्रयम् एतेषु दोषेषु एकः अपि दोषः न विद्यते तादृशलक्षणमेव सम्यक् लक्षणं स्वीकर्तव्यम् इत्युक्ते लक्षणं किं भवेत् इति चेत् लक्ष्यभिन्नेषु कुत्रापि नास्ति लक्ष्येषु सर्वत्र अस्ति यः असाधारणधर्मः तादृशधर्मः एव लक्षणम्
तर्हि कथं वक्तुं शक्यते इति चेत् अव्याप्ति अतिव्याप्ति असम्भवदोषत्रयशून्यत्वे सति असाधारणधर्मवत्वं लक्षणस्य लक्षणम् इति एवं वक्तुं शक्यते। इत्युक्ते त्रयः अपि दोषाः दोषशून्यत्वं शून्यत्वे सति असाधारणधर्मवत्वं लक्षणस्य लक्षणम्। तर्हि इदानीं दोषाः इति उक्तं। तर्हि दोषाः अव्याप्तिदोषः नाम कः? लक्ष्यैकदेशे एव लक्षणस्य घटनं, न तु सर्वादेशे। इत्युक्ते यथा अत्र कपिलत्वं गोः लक्षणम् इति अहं वदामि चेत् कपिलत्वं तु सर्वासु गोषु नास्ति खलु। कपिलत्वं कासुचित् गोषु एव कपिलत्वं वर्तते। अन्याः अपि गावः सन्ति यत्र कृष्णत्वं वर्तते, श्वेतत्वं वर्तते। अतः कपिलत्वं गोः लक्षणम् इति वयं वदामः चेत् अव्याप्तिप्रसङ्गः। श्वेतगवी कपिलत्वं कपिलत्वस्य अभावः, अतः अव्याप्तिदोषः अस्ति। कपिलत्वं गोः लक्षणम् इति वक्तुं न शक्यते, यतोहि अस्मिन् लक्षणे दोषः वर्तते, अव्याप्तिदोषः वर्तते। कपिलायाम् एव गवी कपिलत्वं वर्तते, कृष्णायां गवी कृष्णत्वं वर्तते, न तु कपिलत्वम्। एवं श्वेतायां गवी, रक्तायां गति, पीतायां गवी, सर्वत्र तु कपिलत्वं न वर्तते। अतः इदं लक्षणं न घटते। तर्हि एकदेशे एव अयं लक्षणं वर्तते इति कृत्वा अतिव्याप्तिग्रस्तः अयं ग्रस्तं लक्षणम्। अव्याप्तिदोषग्रस्तं लक्षणं, यतोहि सर्वत्र न वर्तते। अतः कपिलत्वं गोः लक्षणम् इति वक्तुं न शक्यते। अतिव्याप्तिः नाम कः इति चेत् लक्ष्ये सर्वत्र लक्षणं घटते, परन्तु किञ्चित् अलक्ष्ये अपि घटते, लक्षणम् अलक्ष्ये अपि घटते। अतिव्याप्तिदोषः लक्षणं लक्ष्ये अपि घटते, अलक्ष्ये अपि घटते। तर्हि लक्ष्यवृत्तित्वे सति अलक्ष्यवृत्तित्वम् एव अतिव्याप्तिः। लक्ष्ये वर्तते, अलक्ष्ये अपि वर्तते। यथा शृङ्गित्वं गोः लक्षणम् इति वयं वदामः चेत्, तर्हि शृङ्गित्वं तु सर्वासु गोषु वर्तते, सर्वासु गोव्यक्तिषु तु शृङ्गं विद्यते, किन्तु लक्ष्यभिन्नासु अजा महिष्यादिषु अपि शृङ्गं वर्तते खलु। तस्मात् अलक्ष्ये अजमहिषादिषु अपि लक्षणस्य गतत्वाद् अतिव्याप्तिदोषः भवति। शृङ्गित्वं गोः लक्षणम् इति वक्तुं न शक्यते। अतिव्याप्तिदोषग्रस्तं लक्षणम्। असम्भवः इत्युक्ते यद् लक्षणमिति स्वीकृतं तद् लक्ष्ये कुत्रापि नास्ति, न सम्भवति एव। असम्भवः, न सम्भवः, असम्भवः। लक्षणं लक्ष्ये कुत्रापि न सम्भवति, तत्र अयं दोषः असम्भवदोषः। यथा एकशपवत्वं गोः लक्षणम् इति उच्यते चेत् एकशपत्वं कुत्रापि गोषु कुत्रापि गवी न वर्तते। गोषु तु सर्वदा द्विशपत्वमेव वर्तते, अश्वे एव एकशपत्वं वर्तते। तर्हि एकशपत्वं गोः लक्षणम् इति वदामः चेत् असम्भवदोषः अस्ति, कुत्रापि एकशपत्वं नास्ति। तर्हि गवी तु शपद्वयं वर्तते, तर्हि एकशपत्वम् इति लक्षणं कुत्रापि न सङ्गच्छते इति कृत्वा असम्भवदोषग्रस्तम् इदं लक्षणम्। एतद् दोषत्रयरहितम्, अव्याप्त्य अतिव्याप्ति असम्भवदोषरहितं दोषत्रयशून्यः धर्मः, यः असाधारणधर्मः, तदेव लक्षणम्। असाधारणः इत्युक्ते किम् इति चेत् तत्र दोषत्रयं न भवेत्।
एवं तादृशसाधारणलक्षणम् इति निष्पन्नम्। यथा उदाहरणार्थं सास्नादिमत्वं गोः लक्षणम् इति। सास्ना इत्युक्ते भारतीयासु गोषु कण्ठभागे कश्चन अवयवविशेषः सास्नादयः तु सर्वासु गोषु भवन्ति, अन्यत्र नैव भवन्ति इति कृत्वा सास्नादिमत्वं गोः लक्षणम् इति वदामः चेत् अत्र दोषाः न भवन्ति। अथवा गन्धवत्वं पृथिव्याः लक्षणं, गन्धः अस्मिन् लक्षणे अपि दोषाः न सन्ति, यतोहि गन्धः केवलं पृथिव्यामेव भवति, न अन्यत्र। तस्मात् गन्धवत्वं पृथिव्याः असाधारणधर्मः, अव्याप्ति अतिव्याप्ति असम्भवदोषत्रयशून्यः अपि भवति, अतः लक्षणं पृथिव्याः। तदेव तत्र उद्देशः कः इति दृष्टं, लक्षणस्य लक्षणं किम् इति अपि दृष्टम्। अनन्तरं परीक्षा इत्युक्ते यद् लक्ष्यम् अस्ति तस्य इदं लक्षणम् इति उक्तं, तदिदं लक्षणं सम्भवति वा न वा इति विचारः, यदा विचारः क्रियते, यद् उक्तं तद् लक्षणं सम्भवति वा न वा इति विचारः परीक्षा। इदानीं सास्नादिमत्वं गोः लक्षणम् इति उक्तं, तर्हि इदं लक्षणं सङ्गच्छते वा, कुत्रपि दोषः अस्ति वा, एवं परीक्षां यदा वयं कुर्मः तदेव परीक्षा। एतादृशलक्षणं लक्ष्ये वर्तते वा न वा इति विचारः एव परीक्षा। उद्देशस्य लक्षणस्य इदानीं द्वितीयं तु लक्षणं दृष्टं, प्रथमं तु उद्देशः केवलं नाममात्रेण उल्लेखः, द्वितीयं तु लक्षणम् उच्यते, दोषत्रयरहितं लक्षणम् उच्यते। तदनन्तरं परीक्षा क्रियते, इदं लक्षणम् अत्र सङ्गच्छते वा न वा इति परीक्षा क्रियते, लक्ष्ये वर्तते वा न वा इति। तर्हि उद्देशस्य लक्षणस्य परीक्षायाः च किं फलं वर्तते इति चेत्, तत्र उद्देशस्य फलं किम् इति चेत् केवलं पक्षस्य ज्ञानम्, इत्युक्ते पदार्थाः सन्ति, केवलं पदार्थानां ज्ञानं, सप्तपदार्थाः सन्ति, के ते पदार्थाः इति नाममात्रेण उल्लेखः इति तादृशज्ञानं, पक्षज्ञानम् एव उद्देशस्य फलं। लक्षणस्य फलं किम् इति चेत् इतरभेदज्ञानं, अयं या गौः वर्तते अथवा इयं या गौः वर्तते, सा गौः अन्येभ्यः भिन्ना वर्तते, तर्हि इतरात् पृथक् वर्तते, भेदः वर्तते इति कृत्वा अयम् अस्मात् भिन्नः, पृथ्वी जलात् भिन्ना इत्यादिरूपेण लक्षणस्य फलं। लक्षणेन भेदज्ञानं भवति इति एव तात्पर्यं, भेदज्ञानं भवति। उद्देशस्य फलमस्ति पक्षज्ञानं, लक्षणस्य फलमस्ति भेदज्ञानं। परीक्षायाः फलं लक्षणे दोषाणां परिहारः। यदि लक्षणे कश्चन दोषः वर्तते तदा तस्य निवारणं परीक्षायाः फलम् इति अत्र फलत्रयं वर्तते। एतावता अवगतं वा? अवगतं भगिनि। उद्देशस्य लक्षणं किम् उक्तवती तत्र? उद्देशस्य फलं पक्षज्ञानं। पक्षज्ञानम्, अस्तु अस्तु अस्तु, अवगतं भगिनि, अवगतं। पक्षज्ञानं। परन्तु तर्कसङ्ग्रहे परीक्षा इति न कृता वा, परीक्षा कृता वा? तत्र नास्ति इति भाति किल। तर्कसङ्ग्रह तत्र लक्षणस्य उल्लेखः एव अस्ति, परीक्षा न कृता इति अस्माभिः पठितं किल पूर्वं। तत्तु विद्याधरीपुस्तके तत्र आसीत्। अस्तु, एवं वा? अस्तु। अत्र तु परीक्षा इत्यपि अस्ति। एवं लक्षणे दोषः अस्ति चेत् किं भवति, इदं नास्ति चेत् दलसार्थक्यं सर्वं कुर्मः खलु। हा, दलसार्थक्यं तदेव परीक्षा अस्ति किल। अस्तु अस्तु।
तर्हि किम् अग्रे गच्छामः वा? आम् आम् अग्रे गच्छामः। एतत् पठितमेव पूर्वमपि तत्र अस्तु। ओके तर्हि ओके तर्हि इदानीं तत्र उद्देशग्रन्थः उद्देशप्रकरणम् आरब्धम्। ओके तर्हि द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः सप्तपदार्थाः इति मूलवाक्यम्। द्रव्यगुणकर्मसामान्यविशेषसमवायाभावः सप्तपदार्थाः। तर्हि इदानीं तर्कसङ्ग्रहदीपिकायां पदार्थान् विभजते द्रव्येति, तत्र पदार्थान् विभजते द्रव्येति पदस्य अर्थः पदार्थः इति व्युत्पत्त्या अभिधेयत्वं पदार्थसामान्यलक्षणं लभ्यते। ननु अत्र विभागादेव सप्तत्वे सिद्धे सप्तग्रहणं व्यर्थम् इति चेत् न अधिकसंख्याव्यवच्छेदार्थत्वात्। ननु अतिरिक्तपदार्थः प्रमितः वा न वा न आद्यः प्रमितस्य निषेधायोगात् नान्त्यः प्रतियोगी प्रमितिं विना निषेधानुपपत्तेः इति चेत् न पदार्थत्वं द्रव्यादि सप्त अन्यतमत्वव्याप्यम् इति व्यवच्छेदार्थत्वात्। ननु सप्तान्यतमत्वं सप्तभिन्नभिन्नत्वम् इति वक्तव्यम्। एवं च सप्तभिन्नस्य अप्रसिद्ध्या कथं सप्त अन्यतमत्वव्याप्तिनिश्चयः इति चेत् न द्रव्यादि सप्त अन्यतमत्वं नाम द्रव्यादिभेदसप्तकाभाववत्वम् अत दोषविरहात् एवम् अग्रे अपि द्रष्टव्यम्। बहु लोडेड् अस्ति अत्र। आं भगिनि। तर्हि भगिनि अत्र आह इत्युक्ते भ्रू धातुतः किल? आम् उच्यते इति अर्थः। उच्यते इति अर्थः किल आह। तर्हि इदानीम् उद्देशग्रन्थः आरब्धः। द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः सप्तपदार्थाः इति। इदानीं तर्कदीपिकायाम् उक्तं पदार्थान् विभज्यते, केवलं नाममात्रेण उक्तं पदार्थान् विभज्यते। अत्र सप्तपदार्थाः सन्ति इति किमपि न उक्तम्। आदौ एव विभागः आरब्धः। द्रव्यगुणकर्मसामान्यविशेषसमवायाभावः सप्तपदार्थाः इति विभागः आरब्धः। तर्हि पदार्थः द्रव्य इति पदार्थान् विभजते। पदस्य अर्थः पदार्थः। पदार्थः इत्यस्य कः अर्थः इति चेत् अत्र पदानि भवन्ति। इदानीं घटः इति एकं पदमस्ति घटः। तर्हि घटः इति पदं, तर्हि मम पुरतः घटः साक्षात् एकं वस्तु वर्तते। तद् वस्तु एव पदार्थः। पदस्य यः अर्थः अस्ति तदेव पदार्थः। घटः इति पदम् अस्ति। तर्हि मम पुरतः एक कम्बुग्रीवादिमान् आकारयुक्तः कश्चन अर्थः वर्तते, स एव पदार्थः। तर्हि पदार्थः इति पदार्थस्य सामान्यलक्षणं किम् इति चेत् अभिधेयत्वम्। अभिधाविषयः इत्युक्ते यस्य नामकरणं शक्यते तत्सर्वमपि पदार्थः इति वयं वदामः। मम पुरतः घटः, तर्हि घटः इति नामकरणमस्ति, पटः इति नामकरणमस्ति, पुस्तकं, सङ्गणकम् इति। एवं रीत्या यत्किमपि मम पुरतः अस्ति तत् सर्वस्य नामकरणं शक्यते। ज्ञानस्य विषयः इति सर्वे अपि सन्ति। अभिधेयत्वं तत्र वर्तते, अभिधायाः विषयत्वं तत्र वर्तते इति कृत्वा पदार्थस्य सामान्यलक्षणमस्ति अभिधेयत्वम्। तर्हि तदेव पदार्थः इत्युक्ते यस्य नामकरणं शक्यते तत्सर्वमपि पदार्थः। तत्र व्युत्पत्ति इति किमर्थं लिखितं भगिनि? व्युत्पत्ति अभिधेयत्वम् इत्युक्ते पदस्य अर्थः पदार्थः इति व्युत्पत्तिः अस्ति खलु। पदार्थः इत्यस्य व्युत्पत्तिः पदस्य अर्थः इति व्युत्पत्त्या पदार्थः इत्युक्ते अभिधेयत्वम् इत्येव पदार्थत्वम्।
ननु अत्र विभागादेव सप्तत्वे सिद्धे सप्तग्रहणं व्यर्थम् इति चेत् न। तर्हि इदानीं पूर्वपक्षी पृच्छति, तर्हि अत्र यदि अत्र ग्रन्थकारः वदति द्रव्यगुणकर्मसामान्यविशेषसमवायाभावः पदार्थाः इति वदति चेत् सप्तपदार्थाः सन्ति इति न अवगच्छामः वा? द्रव्यगुणकर्मसामान्यविशेषसमवायाभावः पदार्थाः इति वदतु, किमर्थं सप्त इति वदति? केवलं विभागं वदति चेदेव सप्त इति अवगच्छामः खलु। यदि कोऽपि वदति रामः लक्ष्मणः सीता कैकेयी इति वदति चेत् कैकेयी इति जनाः इति वदति चेत् तर्हि तत्र चत्वारः जनाः सन्ति इति अवगच्छामः। तर्हि किमर्थं पुनः वक्तव्यं राम लक्ष्मण सीता कैकेयी चत्वारः जनाः सन्ति इति किमर्थं वक्तव्यम्? अवगच्छामः खलु चत्वारः सन्ति इति। एवमत्र द्रव्यगुणकर्मसामान्यविशेषसमवायाभावः पदार्थाः इति वदतु, सप्त इति किमर्थं वदति? किमर्थं व्यर्थम् अधिकं वदति इति। ननु अत्र विभागात् एव सप्तत्वे सिद्धे सप्तग्रहणं व्यर्थम् हि सेयिङ्ग्, सप्तग्रहणं व्यर्थं। पूर्वपक्षी वदति सप्तग्रहणं व्यर्थं, किमर्थम् अधिकं वदति इत्युक्ते ये शास्त्रकाराः सन्ति, ये शास्त्रं लिखन्ति, ते यावत् आवश्यकं तावदेव वदन्ति, अधिकं न वक्तव्यम्। इत्युक्ते अहं बहु किमपि वदामि इति कृत्वा बहु किमपि न वक्तव्यं, यावत् आवश्यकं यद् वयं वाक्येन अवगन्तुं शक्नुमः तत् पुनः तद् वक्तुं पृथक् पदस्य आवश्यकता नास्ति। एवं व्यर्थं न वक्तव्यम्। अल्पाक्षरम् इति तत्र बहु प्राधान्यं वर्तते। अस्माकं जीवने अपि यावत् आवश्यकं तावदेव वक्तव्यम्, अधिकम् अहं सम्यक्तया वक्तुं शक्नोमि इति कृत्वा अधिकं न वक्तव्यम्। एवम् अत्र किमर्थं सप्तग्रहणं कृतं, सप्तग्रहणं व्यर्थम् इति वदति पूर्वपक्षी। तर्हि सिद्धान्ते वदति न अधिकसंख्याव्यवच्छेदार्थत्वात् इति सः वदति। सः वदति न सप्तग्रहणं किमर्थम् इति वदति इति चेत् इतोपि अधिकपदार्थाः न सन्ति, केवलं तावदेव। जगति सप्तसु पदार्थेषु सर्वेषां ग्रहणं शक्यते। अत्र लोके ये ये पदार्थाः सन्ति तेषां सर्वेषां ग्रहणं सप्तसु एव भवति, तस्मात् अधिकपदार्थः नास्ति इति सः वदति। अधिकसंख्याव्यवच्छेदार्थम् अधिकसंख्या नास्ति इति वक्तुं, न्यूनसंख्या नास्ति अधिकसंख्या नास्ति इति स्पष्टतया वक्तुं सप्त इति उक्तम् इति वदति सिद्धान्ति। तर्हि पूर्वपक्षी पुनः पृच्छति, ननु अतिरिक्तपदार्थः प्रमितः वा न वा? नाद्यः प्रमितस्य निषेधायोग्यात्। तर्हि इदानीं वदति अतिरिक्तपदार्थः यः पदार्थः इत्युक्ते सप्तपदार्थाः एव सन्ति, अधिकसंख्याव्यवच्छेदार्थम् अधिकसंख्यायाः निराकरणार्थम् एवं सप्त इति उक्तं। तर्हि अधिकसंख्या, तर्हि अष्टमपदार्थः अस्ति वा न वा? अष्टमपदार्थः ज्ञातः वा न वा? अष्टमपदार्थः यदि ज्ञातः तदानीं कथं निषेधयितुं शक्यते, कथं निराकर्तुं शक्यते? अष्टमपदार्थः अस्ति इति जानाति चेत् तर्हि कथं निवारयितुं शक्यते? नान्त्यः प्रतियोगी प्रमितिं विना निषेध अनुपपत्तेः इति चेत् तर्हि यदि अतिरिक्तपदार्थः अष्टमपदार्थः अस्ति ज्ञायते इति वदति चेत् निराकर्तुं न शक्यते। यदि नास्ति इति वदति चेत्, अष्टमपदार्थः एव नास्ति इति वदति चेत् तर्हि किमर्थं निराकरणीयम्? अस्ति चेदेव निषेधः खलु। प्रतियोगी, इदानीं केवलं घटाभावः अस्ति इति अहं वदामि चेत्, यदि घटः इति पदार्थः एव लोके नास्ति, घटाभावः अस्ति इति वदामि चेत् तेन कः अर्थः भवति? अर्थः न भवति खलु। घटः अस्ति चेत् घटाभावः अस्ति इति अवगन्तुं शक्नोमि। घटः इति पदार्थः एव नास्ति चेत् कथं तस्य निषेधः? तर्हि अष्टमपदार्थः न ज्ञातः, अष्टमपदार्थः न प्रमितः इत्युक्ते न ज्ञातः एव। अष्टमपदार्थः अस्ति इति न ज्ञायते एव, तर्हि कथं वा निषेधयितुं शक्यते इति पूर्वपक्षी पृच्छति। तर्हि अधिकसंख्याव्यवच्छेदार्थम् इति उक्तं, परन्तु तादृश अधिकसंख्या अष्टमपदार्थः ज्ञातः वा न वा? ज्ञातः चेत् निराकर्तुं न शक्यते। तर्हि न ज्ञातः चेत् तर्हि निषेधस्य आवश्यकता नास्ति।
सिद्धान्ते यदुक्तम् अधिकसङ्ख्याव्यवच्छेदार्थं तद् तादृश प्रतिपादनं सम्यक् नास्ति इति पूर्वपक्षी वदति। तर्हि अहं किं वदामि भगिनी, अत्र एव स्थगनं कुर्मः, यतोहि इतोपि तत्र विवरणम् अधिकं दातव्यमस्ति। पदार्थत्वं द्रव्यादिसप्तान्यतमत्वं व्याप्यम् इति सर्वं तद् अन्तिमवाक्यचतुष्टयम् अग्रिमसप्ताहे चिन्ता मास्तु भगिनि, एतत् सर्वं पुनः श्रोष्यामि, यतोहि तत्र श्रोतव्यमेव अस्ति पुनः। शृणोतु, आम् आम् अवश्यम्। अत्र एतावता यदुक्तं तत् तस्य ग्रहणं करोतु। अन्तिमवाक्यत्रयम् अग्रिमसप्ताहे पश्यामि, यतोहि तत्र सप्तान्यतमत्वं व्याप्यं, सप्तान्यतमत्वं, सप्तभिन्नभिन्नत्वम्, एतत् सर्वम् एकेन वाक्येन वक्तुं न शक्नोमि, अतः किञ्चित् विवरणं। चिन्ता, प्रमितः इत्युक्ते ज्ञातः एव किल भगिनि, न ज्ञातः ज्ञातः ज्ञातः। समीचीनं भगिनि। तर्हि भवती वदतु, अग्रिमं बुधवासरे भवति वा, यदि यस्मिन् अपि दिने तत्र भवत्याः। ऐ केन् डू इट् आन् ध्वनिमुद्रणं स्थगनं करोमि क्षणम्।